नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मि नमोस्तुते नमस्ते गरुडारुडे कोलासुरभयङ्करि कुमारी वैष्णवी ब्राह्मी महालक्ष्मि नमोस्तुते सर्वज्ञे सर्ववर्दे सर्वदुःखभयङ्करि सर्वदुःख हरे देवि महालक्ष्मि नमोस्तु सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मि नमोस्तुते आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगसे योगसम्भूते महालक्ष्मि नमोस्तुते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मि नमोस्तुते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशि जगन्माता महालक्ष्मि नमोस्तु श्वेताम्बरधरे देवि नानालङ्कारविभूषिते जगत्स्थिते जगन्माता महालक्ष्मी नमोस्तु ते नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मि नमोस्तुते नमस्ते